अद्य पाठः वर्णमालापरिचयः अस्माभिः कार्यः वर्तते। इतः पूर्वम् अस्माभिः व्याकरणस्य परम्परा, ततः परं सूत्रं किं भवति, सूत्रप्रकाराः के, शब्दप्रकटनस्य उपायाः, धातुप्रकटनस्य उपायाः इति विविधाः विषयाः आलोचिताः। तत्र सामान्यतः ते सर्वेपि विषयाः व्याकरणविषये प्रवेशाय अनुकूलाः आसन्। अधुना साक्षात् व्याकरणस्यैव अन्तःस्थिताः ये विषयाः सन्ति तेषाम् इदम् आलोचनं। तत्र धातुप्रकटनस्य उपायः, शब्दप्रकटनस्य उपायः, वर्णप्रकटनस्य उपायः इति तेऽपि व्याकरणस्य अन्तःस्थिताः एव विषयाः आसन्। तद्वत् अयं सर्वादौ वर्णमाला, वर्णानां माला, वर्णमाला अथवा वर्णाः, अक्षराणि इत्यपि उच्यते। वर्णः अक्षरम् इति शब्दद्वयं सामान्यतः अस्ति। एवं रूपेण भवतु। वयं हिन्द्यादिभाषासु भारते पश्यामः, एवं रूपेण वर्णाः सन्ति इति जनाः वदन्ति। एवं पाठ्यते बहुत्र। अ आ इ ई उ ऊ ऋ ऋ लृ, कदाचित् अयं वर्णोऽपि नास्ति। ए ऐ ओ औ, क ख ग घ, अयं वर्णोऽपि बहु क्वचित् क्वचित् न भवति। एवमपि अस्ति। एतद्विषयेपि एवं चिन्तयितुं शक्यते। च छ ज झ ञ, अयमपि क्वचिदस्ति क्वचित् नास्ति। अत्र भारतीयभाषासु किञ्चित् वैचित्र्यमस्ति। ट ठ ड ढ ण, त थ द ध न, प फ ब भ म, य र ल व श ष स ह इति एवं वर्णाः सन्ति। क्वचित् क्वचित् केचित् वदन्ति अयमपि वर्णः वर्तते, त्र इत्यपि वर्णः वर्तते, क्ष इत्यपि वर्णः वर्तते, श्र अयमपि वर्णः वर्तते इति वदन्ति। परन्तु एते न वर्णाः, एते वर्णाः न सन्ति इति बोद्धव्यम्। अथवा अक्षराणि न सन्ति। संयुक्ताक्षरप्रकटनाय प्रयुक्तं चिह्नमात्रम् अस्ति, परन्तु अयं न मूलवर्णः इति अत्र अवधेयम् अस्ति। क्वचित् इतोपि अन्ये वर्णाः, यथा हिन्दीभाषायाम् अयमपि वर्णः अस्ति। ड वर्णः वर्तते, तस्मात् अधः एकं चिह्नं दीयते इत्यपि सामान्यतः। अथवा क्वचित् क्वचित् ज वर्णः भवति, तत्र अधः एकम् एवं बिन्दुचिह्नं दीयते। एवं रूपेणापि हिन्दीभाषायाम् अथवा वङ्गभाषायाम् अन्यत्र अन्यत्र तथा वर्णाः दृश्यन्ते। परन्तु संस्कृतभाषायाम् एते वर्णाः न सन्ति इति बोद्धव्यम्। चिह्नानि एवं लेखनप्रकारः नास्ति। एतद् ध्वनिः अस्ति न वा इति भिन्ना कथा। अनेन वर्णेन यः ध्वनिः प्रकट्यते, सः ध्वनिः संस्कृते अस्ति न वा इति भिन्ना कथा। परन्तु लेखनकाले ईदृशं चिह्नं संस्कृते न व्यवह्रियते। अन्यत्रापि न न इत्येवं रूपेण नकारः कदाचित् हिन्द्यां स्यात्, न ज्ञायते। भवतु। एवं रूपेण अत्र बोद्धव्यं, लोके अथवा सामान्यतः भारतीयभाषासु इदम् अस्ति। अत्र एवमपि कदाचित् अम् अः इति यदि स्यात्, क्वचित् तु स्यात्, अन्यथा नापि स्यात्, भिन्ना कथा। तर्हि एवं रूपेण कति वर्णाः जाताः एते? अ, षट्चत्वारिंशत् वर्णाः सन्ति मन्ये, न वा? आहत्य कति वर्णाः इति चेत् गणितज्ञाः षट्चत्वारिंशत्। षट्चत्वारिंशत् षट्चत्वारिंशत् वर्णाः सन्ति इति वयं पश्यामः। भवतु। एवं रूपेण काचित् वर्णसङ्ख्या लोके, भारतीयभाषासु न्यूनाधिक्येन प्रसिद्धा। संस्कृते किमस्ति इति किञ्चित् आलोचनीयम्। संस्कृते का व्यवस्था? संस्कृते तु अ आ अ प्लुतः इति त्रयः, इ ई ई इति त्रयः,
उ उ ऊ इति त्रयः, ऋ ऋ ऋ इति त्रयः, ल तस्य प्लुतः भवति ल इति। ततः परम् ए ऐ, ए ए ऐ ऐ प्लुतः, ओ ओ, औ औ इति प्लुतः। एवं कति सन्ति एते? 22। ततः परं क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म एवं 25 सन्ति। य ञ र ल व श ष स ह इति 11 वर्णाः सन्ति। ळ इति एकः वर्णः अग्निमीळे इत्यादि स्थानेषु दृश्यते। अनुस्वारः स च एवं रूपेण सामान्यतः क्वचित् प्रकटनसौकर्यार्थम् अम् इति रूपेण। विसर्गः कदाचित् वर्णमालयम् अम् अः जिह्वामूलीयः उपध्मानीयः इति एवं रूपेण। जिह्वामूलीय उपध्मानीययोः प्रकटनं कथं भवति? सामान्यतः लौकिकभाषायां तु नास्ति, अस्य प्रकटनं न क्रियते, वेदे क्रियते। तत्र ईदृशं चिह्नं किमपि क्रियते जिह्वामूलीय उपध्मानीय प्रकटनार्थम्। अवगम्यते वा? annotate कर्तव्यं चेत् अस्य आकारवर्धनं कर्तव्यमस्ति। कथम् आकारः वर्धेत? एवं भवतु, ईदृशं चिह्नं भवति। अत्र जिह्वामूलीयस्य उपध्मानीयस्य एवं चिह्नं सामान्यतः। तर्हि कति वर्णाः सन्ति भोः? 22, 25, 11। अत्र एते 5 इति योगं कुर्मः चेत् का संख्या भवति? संख्यां वदन्तु। योगः क्रियते चेत् एवम् आयाति वा? 63। 63 आयाति, आम् सम्यक् आम् अस्ति, आयति। आयाति। भवतु। तर्हि एवं रूपेण एते वर्णाः सन्ति इति सामान्यतः। तर्हि संस्कृते यकारस्य भेदद्वयं, लकारस्य भेदद्वयं, वकारस्य भेदद्वयम् इति अस्ति। अत्र अन्यासु भाषासु प्लुतानां ग्रहणं नास्ति, अत्र प्लुतानामपि ग्रहणं वर्तते। अपि च एतेषाम् अनुस्वार विसर्ग जिह्वामूल्य उपध्मानीय इति एतेषां गणना वर्णमालायां वर्णत्वेन क्रियते न वा इति, तस्मात् अत्र पार्थक्यं भवति। तत्र वर्णविषये एकः श्लोकः प्रसिद्धः वर्तते पाणिनीयशिक्षायाम्। एवं रूपेण सः त्रिषष्टिः चतुष्षष्टिः वा वर्णाः शम्भुमते मताः इति एकं वचनमस्ति। त्रिषष्टि अत्र संधिः क्रियते चेत् त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः। शम्भु नाम कश्चित् आचार्यः वर्तते, न ज्ञायते कः अयं। का समस्या? तत्र चन्द्रबिन्दु इत्यस्य भिन्नः प्रयोगः नास्ति वा? केवल यः य न, उपरि तत् तद् अस्ति अग्रे अग्रे स्पष्टी वर्ण भविष्यति। तत्र। चन्द्रबिन्दुः यदा दीयते तदा चन्द्रबिन्दुः न पृथक् ध्वनिः, अग्रे स्पष्टं भवेत्। त्रिषष्टिः एवं। चतुष्षष्टिर्वा वर्णा शम्भुमते मता। शम्भुः नाम कश्चित् प्राचीनाचार्यः वर्तते। तन्मतेन त्रिषष्टिः षट्त्रिंशत् त्रिषष्टिः इति षट् षट्त्रिंशत् न त्रिषष्टिः त्रिषष्टिः इति रूपेण त्रिषष्टिः चतुष्षष्टिः वा वर्णाः शम्भुमते मताः। एवं रूपेण अत्र किञ्चिदस्ति।
वर्णानां विषये यद्यपि ळकारस्य ग्रहणं कृतं तथापि अत्र कथं चतुष्षष्टिः न भवन्ति इति एकः प्रश्नः अवशिष्यते। अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानी ळ इति पञ्चवर्णाः गृहीताः तर्हि चतुष्षष्टिः आवश्यकः खलु भवतु। अत्र आचार्यः, अत्र वदतु। अवर्णस्य अष्टादशभेदाः कुतः न ते गृहीताः? तद्विषये अग्रे चिन्तनं भवेत्। सामान्यतः यतोहि केनचित् आचार्येण वर्णसङ्ख्या एवम् उक्ता अस्ति शिक्षायां, तर्हि सा कथम् इति अत्र उक्तम्। एकस्य वर्णस्य अष्टादशभेदाः यदा भवन्ति तेषां गणना कृता चेत् कति वर्णाः भवेयुः इति विषयः अग्रे अस्ति। वर्णविषयः न अत्र समाप्तः, अग्रे अस्ति एव। यदा तानि सूत्राणि आयास्यन्ति तदा इदम् इतोपि स्पष्टं भवेत्। अस्य सविस्तरं विवरणम् अग्रे अस्ति। अधुना एतावता अलम्, सोऽपि विषयः अग्रे अस्ति। अत्र पाणिनिमुनिना या वर्णमाला गृहीता सा भिन्ना वर्तते। वर्णमाला अथवा वर्ण आयोजनं यत् महेश्वरात् लब्धं तत् किञ्चित् भिन्नं वर्तते। इदम् आयोजनं पाणिनितः पूर्वमस्ति। वर्णानाम् एवं क्रमेण विन्यासः स्थापनम् अ आ अ ई उ ऊ उ ऊ उ इति एवं रूपेण अनेन क्रमेण यद् आयोजनमस्ति तत् पाणिनेः पूर्वमेव कृतमस्ति। पाणिनिः स्वयम् एतद्विषये तत्र चुटु इत्यादिकं सूत्रं यदा करोति तत्र च वर्गः ट वर्गः इति वर्गाणां ग्रहणं करोति पाणिनिः स्वयं। तर्हि पाणिनिः इमां वर्णमालां जानाति। पाणिनेः पूर्वमेव इयं वर्णमाला सिद्धा इति अत्र बोद्धव्यमस्ति। तर्हि अत्र यद् आयोजनमस्ति तत् कथं, तत्र तद्विषये किञ्चित् किञ्चित् अत्र स्पष्टीक्रियते। सर्वादौ स्वराः स्थापिताः सन्ति। सर्वेपि स्वराः आदौ स्थापिताः। ततः परं पञ्चविंशतिः वर्गीयव्यञ्जनानि। वर्गशब्दस्य अर्थः भवति विभागः। तर्हि अयम् एकः विभागः, अयम् एकः वर्गः। तर्हि अस्य प्रथमम् अक्षरं भवति ककारः। तर्हि अयं क वर्गः, क विभागः। क वर्णसदृशाः वर्णाः यस्मिन् विभागे सन्ति स विभागः क विभागः, क वर्गः। तद्वत् अत्र च वर्गः, ट वर्गः, त वर्गः, प वर्गः एवं रूपेण इति पञ्चवर्गाः सन्ति। वर्गाः पञ्च एव गण्यन्ते। तस्मात् वर्गीय व्यञ्जनानि एतानि व्यञ्जनानि सन्ति। यथा आदौ स्वराः स्थापिताः तर्हि तदनन्तरं सर्वाणि अपि व्यञ्जनानि स्थापितानि। व्यञ्जनेषु अपि वर्गीयव्यञ्जनानि सर्वादौ स्थापितानि। ततः परम् अन्तस्थव्यञ्जनानि स्थापितानि। ततः परम् ऊष्मव्यञ्जनानि स्थापितानि सन्ति। अवशिष्टानि तत्र तत्र यथास्थानं बोद्धव्यानि। वर्णमालायां सामान्यतः एतेषां स्थानविषये तथा निर्देशः स्पष्टः नास्ति, परन्तु एतद्विषये यः क्रमः अस्ति स सम्यक् अस्ति। एवं रूपेण अयं क्रमः वर्तते। एवम् अपि किञ्चित् विभागं कुर्मः चेत् इदं स्पष्टं भवेत्। स्वराः व्यञ्जनानि एवं विभागः। ततः परं स्वरेषु, यथा व्यञ्जनेषु किञ्चित् अस्ति, स्वरेषु किञ्चित् एवं वैशिष्ट्यमस्ति। उच्चारणस्थानम् अ इ उ इति तस्य अत्र महान् विषयः नास्ति, परन्तु एतावन्ति व्यञ्जनानि सन्ति तावन्ति शुद्धव्यञ्जनानि सन्ति। स्वराणि सन्ति, क्षम्यतां, शुद्धस्वराः सन्ति। शुद्धस्वराः सन्ति इत्यस्य अर्थः कः? यत् एतेषां स्वराणां निर्माणे द्वयोः स्वरयोः योगः नास्ति इति अत्र बोद्धव्यम्। शुद्ध इति स्वरद्वयस्य योजनेन अथवा वर्णद्वयस्य योजनेन अकारः न जातः, आकारोऽपि द्वयोः योजनेन न जातः, परन्तु अयं यः एकारः वर्तते सः तत्र
अ इ अनयोः मेलनं क्रियते चेत् एकारः उत्पद्यते इति बोद्धव्यम्। तद्वत् अ ओकार विषये यथा अ उ योज्यते चेत् ओकारः उत्पद्यते इति एवं रूपेण अत्र एतानि व्यञ्जनानि सन्ति तानि एते स्वराः सन्ति ते स्वरद्वयस्य योगेन जायन्ते। तस्मात् एते स्वराः अनन्तरं स्थापिताः सन्ति। प्रथमं शुद्धस्वराः ततः परं संयुक्त स्वरयोजनेन निर्मिताः स्वराः स्थापिताः सन्ति इति अत्र एकः विषयः। अत्र व्यञ्जनेषु सर्वादौ वर्गीयव्यञ्जनानि ततः परम् अन्तःस्थानि ततः परम् ऊष्मव्यञ्जनानि स्थापितानि सन्ति, अवशिष्टानि तत्र तत्र। वर्गीयव्यञ्जनेषु वर्गः नाम कः इति उक्तमेव। तर्हि तत्र अयं प्रथमः वर्गः, अयं द्वितीयः वर्गः, अयं तृतीयः वर्गः, चतुर्थवर्गः, पञ्चमवर्गः। वर्गेऽपि आयोजने किञ्चित् वैशिष्ट्यमस्ति। प्रथमं तु तद्वैशिष्ट्यमेव अत्र तालिकायां प्रदर्शितमस्ति। तत् तावत् किञ्चित् पश्यामः। अत्र इमां तालिकां पश्यतु। किं वैशिष्ट्यम् अत्र अस्ति। यथा अयं कु इति अथवा क वर्गः, कु इत्यपि उच्यते, क वर्गः अपि उच्यते। कु इति व्याकरणे, क वर्गः इति लोके। व्याकरणेपि क वर्गः इति व्यवहारः भवति, परन्तु व्याकरणे कु इति, लोके कु इत्यनेन क वर्गः इति न बोध्यते भवतु। अत्र क वर्गस्य आयोजनविषये के वर्णाः क वर्गे सन्ति इति प्रश्नः। तर्हि येषाम् उच्चारणस्थानं कण्ठः वर्तते इति एकः अंशः। द्वितीय अंशः, येषाम् उच्चारणे जिह्वायाः कश्चित् अंशः मुखस्थेन अन्येन अंशेन सम्पूर्णतया स्पृष्टः भवति, संलग्नः भवति। एवं जिह्वायाः अग्रभागः, उपाग्रभागः, मध्यभागः, मूलभागः इति कश्चित् भागः यदा मुखे अन्यत्र स्पृष्टो भवति तदा एवं रूपेण स्पर्शकरणेन ये वर्णाः जायन्ते ते वर्णाः। तर्हि अत्र लक्षणद्वयम् अथवा धर्मद्वयम् अवधेयम्। उच्चारणस्थानं जिह्वायाः स्पर्शश्च। तर्हि जिह्वायाः स्पर्शः यत्र भवति तत् स्थानं कण्ठः एव वर्तते। तस्मात् जिह्वास्पर्शः अत्र वर्तते, एवञ्च कण्ठे तत्र स्पर्शः वर्तते। तस्मात् ते वर्णाः अत्र सङ्गृहीताः सन्ति। तर्हि कण्ठे जिह्वायाः स्पर्शः सम्यक् भवति एतेषां वर्णानाम् उच्चारणकाले। तस्मात् एते वर्णाः एकत्र स्थापिताः सन्ति। अन्यः न कोऽपि वर्णः ईदृशः अस्ति। तद्वत् तालुनः स्पर्शः अथवा जिह्वायाः स्पर्शः तालुनि भवति। जिह्वायाः स्पर्शः तालुनि भवति चेत् ये वर्णाः उच्चार्यन्ते ते एते पञ्चवर्णाः सन्ति। अयं च वर्गः। जिह्वायाः स्पर्शः मूर्ध्नि भवति चेत् ये वर्णाः उच्चार्यन्ते ते वर्णाः ट वर्गस्थ वर्णाः सन्ति। जिह्वायाः अग्रभागस्य दन्तमूलेन संयोगः भवति, स्पर्शः भवति, तदा ये वर्णाः उत्पद्यन्ते ते एते वर्णाः तवर्गीयः वर्णाः अथवा तवर्गः इति उच्यन्ते। द्वयोः ओष्ठयोः परस्परं स्पर्शः भवति चेत् ये वर्णाः उत्पद्यन्ते ते वर्णाः पवर्गस्थ वर्णाः अथवा तेषां वर्णानाम् अयं वर्गः पवर्गः इति उच्यते। इति एवं रूपेण चिन्तनं कृत्वा एते वर्णाः अत्र स्थापिताः। तत्रापि एतेषां पञ्चवर्णानां स्थापनविषये अयमेव क्रमः किमर्थं ककारः प्रथमं, खकारः ततः परं, गकारः तदुत्तरम् इति एवमपि क्रमः कथम् आगतः अथवा किम् अत्र कारणमस्ति तद्विषये अत्र इदं द्रष्टव्यं यत्
वस्तुतः एतस्य कृते व्याकरणस्य किञ्चित् परिचयः अस्ति चेत् अथवा उच्चारणस्थानविषये तथापि किञ्चित् पश्यामः। क इति वर्णस्य उच्चारणार्थं यथा क ख यदि उच्चारणं कुर्मः तर्हि अत्र मुखे प्राणस्य व्यवहारः अल्पः भवति, खकारस्य उच्चारणे अधिकः भवति, पुनः गकारस्य उच्चारणे अल्पप्राणः भवति, घकारस्य उच्चारणे पुनः महान् प्राणः आवश्यकः भवति, ङकारस्य उच्चारणे अल्पः प्राणः। तस्मात् अल्पप्राणः महाप्राणः, अल्पप्राणः महाप्राणः, अल्पप्राणः। तर्हि कश्चित् वदेत् मान्यः सर्वे अल्पप्राणाः एकत्र स्थाप्यन्ताम्, सर्वेपि महाप्राणाः अन्ते स्थाप्यन्ताम्, तेन सौकर्यं भवेत्। तर्हि एवं कुतः न क्रियते? क ग ङ ख घ इति एवं क्रमः अस्तु। तत्रापि कारणमस्ति, इतोपि एकं कारणमस्ति। एतेषां अन्यत्र अन्यत्र भारतीयभाषासु कठोरव्यञ्जनानि इति अत्र प्रसिद्धि। कठोरव्यञ्जनानि एतानि मृदुव्यञ्जनानि इति। तस्मात् आदौ कठोरव्यञ्जनानि स्थापितानि सन्ति, तदनन्तरं मृदुव्यञ्जनानि स्थापितानि सन्ति। अत्र किं कठोरत्वं किं मृदुत्वम् इति विषये अग्रे किमपि सूत्रमस्ति। तत्र कठोरमृदुशब्दप्रयोगः नास्ति, परन्तु एतद्विषये सविस्तरम् आलोचनमस्ति। कुतः एवम् एतेषां कठोरता, कुतः एतेषां मार्दवम् इति विषये तत्र किञ्चित् आलोचनं भवेत्, तदा तत् इतोपि स्पष्टं भवेत्। एतावत् अत्र बोद्धव्यम्। अत्र एवं रूपेण एतयोः आदौ स्थापनस्य कारणम् एतेषाम् उच्चारणविषये किञ्चित् इतोपि सूक्ष्मता अस्ति। तस्मात् पूर्वम् एतेषां स्थापनं कृतम्, एतेषां स्थापनम् अनन्तरं कृतम् अस्ति इति। एते वर्गीयवर्णाः अथवा वर्गीयव्यञ्जनानि एतानि सन्ति इति बोद्धव्यम्। तत्र अयं वर्गे प्रथमः, क वर्गे प्रथमः, क वर्गे द्वितीयः अत्र लिखितमस्ति किल, प्रथमः द्वितीयः तृतीयः चतुर्थः। क्वचित् व्याकरणे वर्गप्रथमाः वर्गद्वितीयाः इति शब्दप्रयोगः अस्ति। तस्मात् क वर्गे प्रथमः अथवा केवलं वर्गप्रथमः इति चेत् एते सर्वे वर्गप्रथमाः, वर्गतृतीयाः, वर्गपञ्चमाः इति अत्र बोद्धव्यं। तत्र व्याकरणे एवं शब्दप्रयोगः आयाति। तस्मात् एवं रूपेण बोधः अत्र आवश्यकः वर्तते। उच्चारणस्थानं तु उक्तमेव। उच्चारणस्थानविषयेपि अग्रे सूत्रमपि अस्ति, तदर्थं व्यवस्था अपि वर्तते किञ्चित्, तस्मादत्र संक्षिप्य उच्यते। अपरञ्च यत् तालुस्थानं तत्तस्तालुस्थाने यवर्णस्य उत्पत्तिः भवति, शवर्णस्य उत्पत्तिः भवति, रवर्णस्य उत्पत्तिर्भवति, शकारस्य भवति, लकारस्य श र श इति अनयोः मूर्ध्नि उत्पत्तिः, दन्तमूले ल स इति अनयोः उत्पत्तिर्भवति। तस्मात् तत्स्थानसम्मुखे एते वर्णाः लिखिताः सन्ति। तत्रापि किञ्चित् भेदः वर्तते। य र ल इति त्रयः तत्र तत्र उत्पन्नाः अन्तस्थाः सन्ति। एते तु उष्माणः सन्ति। श श स ह इति सर्वेपि उष्माणः भवन्ति। विसर्गस्यापि उच्चारणं कण्ठतः एव भवति, तस्मात् अत्र लिखितमस्ति। तस्मात् हकारस्य कण्ठः उच्चारणस्थानमस्ति। श श स ह इति क्रमेण एतेषां सामान्यतः विन्यासः क्रियते। एते उष्माणः भवन्ति, तस्मात् अस्मिन् स्तम्भे स्थापिताः, एतेषाम् अस्मिन् स्तम्भे स्थापनम् इति किञ्चित् आयोजनविषये बोद्धव्यम्। इतोपि एकः वर्णः सामान्यतः व्यवहारे वर्तते, व वर्णः। तस्य विषये किमस्ति? स वर्णः तस्य उच्चारणस्थानम् एकं नास्ति। कण्ठः, तालु, मूर्धा, दन्तः, ओष्ठ इति नास्ति। तस्य उच्चारणस्थानं तु दन्तोष्ठं वर्तते, द्वयोः मेलनेन। तस्मात् अत्र तालिकायां न लिखितं, तावदेव अत्र बोद्धव्यं। सोऽपि अन्तस्थः एव अस्ति, परन्तु उच्चारणस्थानं मिश्रम् अस्ति। एतेषां सर्वेषाम् उच्चारणस्थानं मिश्रं नास्ति। अस्य तु मिश्रं स्थानम् अस्ति, तस्मात् तस्य बहिः स्थापनं कृतम्। य र ल व एतेषां वर्णानाम् अन्तस्थवर्णाः इति उच्यते। श श स ह इति एतेषाम् ऊष्मवर्णाः अथवा ऊष्माणः।
एवं रूपेण लघु सिद्धांत कौमुद्यां वचनमस्ति यणोन्तस्थाः शल ऊष्माणः अग्रे तत् आगमिष्यति। तर्हि एवं रूपेण अत्र बोद्धव्यम् एते सर्वेपि वर्णाः स्पर्शाः स्पर्शाः वर्गीयव्यञ्जनानि स्पर्शव्यञ्जनानि यरलव इति अन्तस्थाः एते स्वराः ऊष्माणः एते तु स्वराः। तस्मात् अत्र किं कर्तव्यं यदि अत्रैव यदि लिखामः तर्हि एते स्वराः ततः परं नैव तत् सम्यक् न भवति। एवं कुर्मः एते स्पर्शाः इति अवगन्तव्यम्। एते अन्तःस्थाः एते एते के ऊष्माणः एते ऊष्माणः भवन्ति। एतेषां विषये यत् चिन्तनमस्ति तत् अन्यत्र भविष्यति। एतेषां कुत्र अन्तर्भावः कर्तव्यः किं कर्तव्यम् इति विषये। तर्हि किम् आगतम् अनेन यत् एते स्वराः सन्ति एते स्पर्शाः सन्ति वर्गीयव्यञ्जनानि वर्गीयाः स्पर्शाः भवन्ति एते अन्तस्थाः सन्ति एते ऊष्माणः ऊष्मस्वरा ऊष्मव्यञ्जनानि सन्ति इति नामानि सन्ति। चत्वारि नामानि सामान्यतः स्वराः यथा स्वराः व्यञ्जनानि इति एकः विभागः तद्वत् अत्र स्वराः स्पर्शाः अन्तस्थाः ऊष्माणः इत्यपि नामानि व्यवह्रियन्ते अग्रे आयान्ति। तस्मात् एवं रूपेण अत्र इदं बोद्धव्यम्। तद् एतानि वैशिष्ट्यानि अत्र लिखितानि अपि सन्ति। भवतु तज्जातम्। अधुना अग्रिमः विषयः अस्ति माहेश्वरसूत्राणि। माहेश्वरसूत्राणि सवर्णपरिचयः जातः। अधुना अस्य परिचयः आवश्यकः वर्तते। अयं महत्त्वपूर्णः विषयः सोऽपि अस्ति एव वर्णानां तत्रापि ज्ञानं सम्यगेव आवश्यकं। तद्विना व्याकरणे किमपि कार्यं न भवति। तस्मात् तदपि मुख्यमेव। अत्र पश्यत द्वयोरपि ध्वनिग्राहकम् उद्घाट्यताम्। अत्र चर्चायाः आवश्यकता वर्तते। एतस्मिन् आयोजने अत्र वर्णानां किमपि विशिष्टम् आयोजनम् अस्ति। एतानि माहेश्वरसूत्राणि उच्यन्ते। महेश्वरः वयमिदं जानीमः कदाचित् अस्माभिः पूर्वं तथा श्रुतं स्यात् अथवा इदं बोद्धव्यं यत् पाणिनिना एतानि सूत्राणि महेश्वरात् लब्धानि तस्मात् माहेश्वरसूत्राणि इति अत्र उच्यते। कदाचित् पाणिनिः यदा गुरुकुले पठनरतः आसीत् तदा एवं जनाः वदन्ति सः तथा सम्यक् न पठति स्म। एवं किं वदन्ति वर्तते सत्यता विषये अधुना अत्र किमपि वक्तुं न शक्यते। तदा गुरुपत्न्या गुरुणा वा स भर्त्सितः न पठति सम्यक् मन्दः इति एवं। तदा अयम् अत्यन्तं खिन्नः सन् तपस्यार्थं प्रयागं गतवान्। प्रयागे अक्षयवटः वर्तते तस्य अधः स्थित्वा कठोरं तपः तप्तवान्। तत्र तस्य तपः दृष्ट्वा महेश्वरः प्रसन्नः। अस्य पाणिनेः मनसि या इच्छा आसीत् तां तु महेश्वरः जानाति एव। तदा महेश्वरेण ढक्का डमरु ढक्कानिनादः कृतः। चतुर्दशवारं ढक्कानिनादः कृतः। अयमेव ढक्कानिनादः अमुं ढक्कनिनादं श्रुत्वा पाणिनिः ज्ञातवान् एतानि सूत्राणि सन्ति। तानि एव सूत्राणि एतानि 14 सूत्राणि सन्ति। महेश्वरेण न उक्तानि परन्तु ढक्कानिनादेन आगतानि महेश्वरात् आगतानि माहेश्वराणि सूत्राणि। माहेश्वरसूत्राणि अथवा माहेश्वराणि सूत्राणि
माहेश्वरसूत्राणि माहेश्वरसूत्र इत्येवं रूपेण अस्य लोके प्रचारः वर्तते। तर्हि एतानि माहेश्वरसूत्राणि सन्ति। अक्षरसमाम्नायः इत्यपि उच्यते। एवम् अन्यानि नामानि सन्ति, परन्तु प्राधान्येन माहेश्वरसूत्राणि इति अत्र मुख्यत्वेन प्रचारः भवति। एतेषु सूत्रेषु एतानि पाणिनिना रचितानि न सन्ति। एतेषु सूत्रेषु किं वैशिष्ट्यम् इति भवद्भिः एकैकशः वक्तव्यम् अस्ति। किं वैशिष्ट्यं दृश्यते वदतु। ध्वनिग्राहकम् उद्घाट्यताम्। हरि ओम्। सर्वेषां सूत्राणां अन्तवर्णे तत्र लन्त् अस्ति। सर्वेषां वर्णानाम् अन्ते व्यञ्जनम् अस्ति। सम्यक्। इतोपि अग्रे उच्यताम्। इतोपि उच्यताम्। वर्णमालायाः या वर्णमाला उक्ता तस्याः कण्ठपाठः आवश्यकः वर्तते। वर्णमालायाः कण्ठपाठं विना व्याकरणे किमपि कर्तुं न शक्यते। एतेषामपि इतः परम् एतेषां कण्ठपाठः, वर्णमालायाः कण्ठपाठः आवश्यकः भवतु। तत् गृहकार्यमस्ति। अत्र उच्यताम् किं वैशिष्ट्यम्। यावत् सम्भवं भवद्भिः वैशिष्ट्यानि वक्तव्यानि सन्ति, तेनैव पाठः अग्रे गच्छेत्। केवलं मया उक्तं चेत् पर्याप्तं नास्ति, भवद्भिः निरीक्षणं कर्तव्यमस्ति अत्र सूक्ष्मेक्षिकया। किं किं ह य व र इत्येतेषाम् एकः समुदायः कृतः। सर्वत्र तु समुदायः वर्तते। केवलं लण् इति सूत्रं विहाय अन्यत्र सर्वत्र समुदायः वर्तते, परन्तु किं तेन समुदायेन किं किं वैशिष्ट्यम्। अत्र लण् इत्यत्र समुदायः नास्ति, हल् इत्यत्र नास्ति, अन्यत्र सर्वत्र समुदायः वर्तते इति भवतु, परन्तु किं वैशिष्ट्यम्। तत्र ऐ उन् ऋल्लिक् एओङ् ऐ औच् हाँ, एतावत् तत्र पूर्वे ये वर्णाः सन्ति ते स्वराः सन्ति। पूर्वं स्वराः सम्यक् तत्पश्चात् अन्तस्थ सम्यक् तत्पश्चात् ते किं महाप्राण नहीं ते कठोर व्यञ्जनानि सन्ति। कठोरव्यञ्जनानि सन्ति वा। मृदुव्यञ्जनानि एवं ततः परं कठोरव्यञ्जनानि। इतोपि तत्रापि किमपि वैशिष्ट्यमस्ति। सम्यक्, इदं सम्यक् उक्तम्। अग्रे अन्तः, इतोपि अन्तः प्रवेशः आवश्यकः। निरीक्षणं कृत्वा वक्तव्यं किं वैशिष्ट्यम् अस्ति। आयोजने अत्र क्रमभङ्गः कृतः किल। वर्णमालायाः नैसर्गिकवर्णमालाक्रमः इति सामान्यतः उच्यते, नेचुरल् आर्डर्। तस्य भङ्गं कृत्वा अत्र सूत्राणि वर्णाः भिन्नक्रमेण स्थापिताः सन्ति इति वयं पश्यामः। तर्हि किमत्र वैशिष्ट्यम् इति वक्तव्यमस्ति। उच्यताम्।
इतोपि विचिन्त्य वक्तव्यम्। अस्माकम् अधुना यत् इदमस्ति मुद्रणं तत् समाप्तिं गच्छेत्। एकनिमेषाभ्यन्तरे इदं समाप्तं भवेत्। तर्हि पुनर् पुनः अनेनैव अत्र उपस्थितिः सम्भवति। एवं। विचिन्त्य वक्तव्यम्। किं किं वैशिष्ट्यं तत्र वर्तते? अ, सर्वेषां वर्णानाम् अन्तवर्णं विहाय तत्र ह अ अस्वरस्य अपि योजनम् अस्ति। यथा ह य एवं र व ट तर्हि एवं ह ह प्लस् अ। ह इत्यत्र ह